श्री गुरुभ्यो नमः। महाभाष्ये पस्पशाह्निकं पठामः। इतः पूर्वं धर्मनियमाधिकरणे विषयाः किञ्चिदिव दृष्टाः। इतः परम् अस्त्यप्रयुक्तः इति वार्तिकम्। शब्दविषयप्रदर्शनाधिकरणम्। अस्त्यप्रयुक्तः अस्ति अप्रयुक्तः सन्ति वै शब्दाः अप्रयुक्ताः इति कश्चन पृच्छति। इदानीम् इतः पूर्वं कथम् उक्तं, शब्दोऽपि सिद्धः, अर्थोऽपि सिद्धः, सम्बन्धोऽपि सिद्धः, एवञ्च सिद्धान् शब्दान् अधिकृत्य अनुशासनं क्रियते इत्युक्तं किल। तर्हि लोके ये शब्दाः साधुशब्दाः सिद्धाः सन्ति तेषां विषये एव व्याकरणशास्त्रं प्रवर्तेत, एवं किल सिद्ध्यति। परन्तु तर्हि किं ज्ञायते, व्याकरणशास्त्रेण यद्यत् यः शब्दः अनुशिष्यते सः सर्वोऽपि शब्दः लोके सिद्धः एव स्यात् इति किल सिद्ध्यति। लोके सिद्धान् शब्दान् अधिकृत्य एव अनुशासनं शब्दानुशासनं क्रियते इत्युक्ते, शब्दानुशासनेन व्याकरणशास्त्रेण ये शब्दाः साध्यन्ते, येषां शब्दानाम् अनुशासनं क्रियते, ते सर्वेपि शब्दाः लोकप्रयोगे अवश्यं भवेयुः किल। तथा एव सिद्ध्यति। परन्तु इदानीं कश्चन पृच्छति, प्रयुक्तानां शब्दानाम् इदम् अन्वाख्यानम् इति वयं वदामः। प्रयुक्तानां शब्दानाम् इदम् अन्वाख्यानं व्याकरणशास्त्रम् इति वदसि, परन्तु व्याकरणशास्त्रेण ये शब्दाः अन्वाख्याताः तेषां शब्दानां मध्ये केचन शब्दाः अप्रयुक्ताः सन्ति। तर्हि अप्रयुक्तानां शब्दानां किमर्थम् अनुशासनं क्रियते अनेन शास्त्रेण इति रीत्या पृच्छति। अस्त्यप्रयुक्ताः सन्ति वै शब्दाः अप्रयुक्ताः, अप्रयुक्ताः शब्दाः सन्ति। प्रदर्शयति ऊष तेर चक्र पेच इति एते शब्दाः अप्रयुक्ताः, कुत्रापि प्रयोगे न सन्ति। तदानीं पृच्छति, भाष्यकारः पृच्छति, किमतः यत् सन्त्यप्रयुक्ताः। अप्रयुक्ताः शब्दाः सन्ति इत्युक्ते सन्तु नाम, अप्रयुक्ताः शब्दाः सन्ति इति किमर्थं मम निकटे पृच्छसि, तद्विषये किमर्थं किं वक्तुम् इच्छसि। किमतः यत् सन्त्यप्रयुक्ताः, अप्रयुक्ताः सन्ति इति यत्, तेन अतः किं भवति। अप्रयुक्ताः सन्ति इत्युक्ते अप्रयुक्तशब्दैः कोऽपि दोषः भवति वा। अप्रयुक्तैः शब्दैः किमर्थं मम निकटे एवं वदसि। किमतः यत् सन्त्यप्रयुक्ताः। तदानीं सः पुनः वदति, ननु प्रयोगः विद्यते, प्रयुक्तानां शब्दानामेव लक्षणं करोमि इति किल भवता प्रथमम् उक्तं। प्रतिज्ञा तथा एव किल उक्ता, सिद्धे शब्दार्थसम्बन्धे इति। तदानीमेव नियमः सिद्ध्यति। यदा तावत् पूर्वमेव शब्दाः प्रयोगे सन्ति, तेषां शब्दानां विषये यदि अनुशासनं कुर्मः तदानीमेव नियमः सिद्ध्यति। कः नियमः। सिद्धे सत्यारम्भः नियमाय भवति इति। एते प्रयोक्तव्याः इत्युक्ते एते एव प्रयोक्तव्याः, अपशब्दाः न प्रयोक्तव्याः इति नियमः सिद्ध्यति। यदि लोकप्रयोगे एव न सन्ति तर्हि तेषां शब्दानां यदि अनुशासनं क्रियते तर्हि नूतनतया तेषां शब्दानां विधानं क्रियते शास्त्रेण इति फलति। अतः वदति, प्रयोगात् हि भवान् शब्दानां साधुत्वम् अध्यवस्यति। एते शब्दाः साधवः इति
शिष्टानां प्रयोगं दृष्ट्वा शिष्टैः प्रयुक्तानां शब्दानां यदि अन्वाख्यानं शास्त्रेण क्रियते तदानीं ते शब्दाः साधवः। साधुशब्दानाम् इदमेव किल लक्षणं। ये शब्दाः शिष्टैः प्रयुक्ताः सन्ति किञ्च येषां शब्दानां व्याकरण अनुशासनमपि अस्ति ते शब्दाः साधवः। परन्तु शास्त्रेण केवलम् अनुशासनं क्रियते, शिष्टैः यदि प्रयोगः न क्रियते तर्हि ते साधुशब्दाः एव न भवितुमर्हति न अर्हन्ति, तर्हि तेपि अपशब्दाः। तर्हि अपशब्दानाम् अन्वाख्यानं शास्त्रेण कृतम् इति फलति किल इति पृच्छति। प्रयोगाद्धि भवान् शब्दानां साधुत्वम् अध्यवस्यति। शब्दानां साधुत्वं शिष्टप्रयोगेन एव निश्चिनोति भवान्। ये इदानीम् अप्रयुक्ताः नामी साधवः। इदानीं के अप्रयुक्ताः? ऊषा तेरा चक्रा पेच इति एते साधुभिः अप्रयुक्ताः। यद्यपि अप्रयुक्ताः तेषाम् अनुशासनं क्रियते, तर्हि अपशब्दानाम् अनुशासनं त्वया क्रियते इति किल सिद्ध्यति इति पृच्छति सः। समाप्तं। तदनन्तरम् इदानीं पुनः भाष्यकारः तं प्रति यः प्रष्टा विद्यते तं प्रति पृच्छति, ननु अस्त्यप्रयुक्तः इति प्रयोगः एव असाधुः इति वदति। त्वया किमुक्तम्? अप्रयुक्ताः शब्दाः सन्ति इति उक्तं किल। यदि अप्रयुक्ताः तर्हि सन्ति इति कथनं न उचितं। यदि सन्ति शब्दाः इत्युच्यते तर्हि अप्रयुक्ताः इति कथनम् अनुचितम्। इदं तावत् विप्रतिषिद्धं परस्परविरुद्धं विद्यते। किं यदुच्यते सन्ति वै शब्दाः अप्रयुक्ताः इति। ऊषा तेरा चक्र पेच इति शब्दाः सन्ति, परन्तु ते अप्रयुक्ताः इत्युक्ते सन्ति इत्युक्ते एव प्रयुक्ताः इत्येव किल अर्थः। एवञ्च सन्ति इति यदि दृढम् उच्यते तर्हि अप्रयुक्ताः इति न वक्तव्यम्। अप्रयुक्ताः यदि उच्यते तर्हि सन्ति इति न वक्तव्यं। परन्तु तदुभयम् उच्यते, विरुद्धम् उच्यते। यदि सन्ति न अप्रयुक्ताः अथ अप्रयुक्ताः न सन्ति। यदि सन्ति इत्युच्यते तर्हि अप्रयुक्ताः इति न वक्तव्यम्। अथ अप्रयुक्ताः इति यदि उच्यते तर्हि सन्ति इति न वक्तव्यं। सन्ति च अप्रयुक्ताश्च इति विप्रतिषिद्धं। परन्तु त्वया कथम् उच्यते सन्ति शब्दाः अप्रयुक्ताः इति तत् विप्रतिषिद्धम् इति प्रथमं तस्य वाक्यं विद्यते किल, तदेव असाधु इति तदनन्तरं वदति। ततः अवश्यं प्रयोगे ते शब्दाः सन्ति इति तदर्थं दृष्टान्तं प्रदर्शयति। त्वया किमुक्तम्? अस्त्यप्रयुक्तः इति उक्त्वा ऊषा तेरा चक्र पेच इति त्वया उक्तं। तर्हि ऊषा तेर चक्र पेच इति प्रयोगं कुर्वन् एव तान् शब्दान् प्रयुञ्जानः एव न सन्ति इति कथनं तावत् अत्यन्तम् अनुचितं किल इति पृच्छति। प्रयुञ्जानः एव खलु भवान् आह इत्युक्ते तत्र प्रयोगं कुर्वाणः एव किं वदसि त्वं सन्ति शब्दाः अप्रयुक्ताः इति। एवञ्च तदेव किं प्रमाणं? शब्दाः सन्ति एवञ्च अप्रयुक्ताः इति कथनं प्रयोगे सन्ति ते शब्दाः अप्रयुक्ताः इति कथनं तावत् प्रत्यक्षविरुद्धम् इति वदति। तदनन्तरं तृतीयं निराकरणार्थं तृतीयं वदति। कश्च इदानीम् अन्यः भवज्जातीयकः पुरुषः शब्दानां प्रयोगे साधुः स्यात् इति किञ्चिदिव अवहेलनं करोति। तत्र भवज्जातीयकः पुरुषः कश्च इदानीम् अन्यः त्वत्सदृशः। भवज्जातीयकः इत्युक्ते त्वत्सदृशः त्वत्समानः कोऽपि पुरुषः अस्मिन् लोके नास्ति। कस्मिन् विषये? साधुशब्दानां प्रयोगविषये त्वत्सदृशः कोऽपि लोके नास्ति। एवञ्च तादृशः त्वमेव एतेषां शब्दानां प्रयोगं कुर्वाणः असि इति कृत्वा ते शब्दाः प्रयोगे सन्ति इत्येव स्वीकर्तव्यं, न सन्ति इति न स्वीकर्तव्यम्। इत्युक्ते
अन्यः न प्रयुङ्क्ते अन्ये जनाः न प्रयुञ्जते इति तत् दृष्टान्तत्वेन आदाय अप्रयुक्ताः इति कथनं मास्तु। शब्दानां प्रयोगे भवज्जातीयकः कोऽपि नास्ति। तादृशेन भवता एव एते शब्दाः मुखतः उक्ताः इत्युक्ते सन्ति इत्येव वयं स्वीकुर्मः। किमर्थम् एवं दोषारोपणं क्रियते इति पृच्छति। कश्चेदानीम् अन्यः भवज्जातीयकः पुरुषः शब्दानां प्रयोगे साधु स्यात् इति भाष्यकाराणां वचनानि। सः तदनन्तरं वदति नैतद्विप्रतिषिद्धं न मम वाक्यं तावत् विप्रतिषिद्धं परस्पर विरुद्धम् इति त्वया उच्यते तत् नाङ्गीकरोमि। नैतद्विप्रतिषिद्धम् अस्ति। अप्रयुक्तः इत्युक्ते अस्ति नाम शास्त्रेण अनुशिष्टाः शब्दाः एते सन्ति इति तावत् ब्रूमः। यदेतान् शास्त्रविदः शास्त्रेण अनुविदधते। शास्त्रविदः शास्त्रकाराः शास्त्रेण इति व्याकरणशास्त्रेण एतेषाम् इत्युक्ते एतादृश चतुर्विधानां शब्दानाम् अनुविदधते। एतेषाम् अनुविधानं कुर्वते इत्युक्ते प्रक्रियादशायाम् ऊष इत्यस्यापि प्रक्रियां प्रदर्शयन्ति शास्त्रकाराः। तेर इत्यस्य चक्र इत्यस्य पेच इत्यस्य एतेषां सर्वेषां प्रक्रियां प्रदर्शयन्ति शास्त्रकाराः। परन्तु ते शब्दाः लोकप्रयोगे न सन्ति इति अहं वदामि। नैतद्विप्रतिषिद्धं सन्ति इति तावत् ब्रूमः। सन्ति इति कस्य आधारेण वदामि, किम् अवलम्ब्य वदामि? शास्त्रकारैः अनुविधानं क्रियते इति तमंशमादाय सन्ति इति वदामि। सन्ति इति तावत् ब्रूमः यदेतान् शास्त्रविदशास्त्रेण अनुविदधते इति। अप्रयुक्ताः इति ब्रूमः यदि लोके अप्रयुक्ताः इति। एवञ्च सन्ति इति अन्यस्मिन् विषये अप्रयुक्तः इति विषयान्तरे इति भेदः इति भेदं प्रदर्शयति। सन्ति इति तावत् ब्रूमः यदेतान् शास्त्रविदः शास्त्रेण अनुविदधते। अप्रयुक्ताः इति ब्रूमः यल्लोके अप्रयुक्ताः इति। एवञ्च प्रथमस्य निराकरणस्य पुनर्निराकरणं कृतं। तदनन्तरं द्वितीयं किं निराकरणं भाष्यकारैः प्रदर्शितं? कश्च इदानीम् अन्यः भवज्जातीयकः पुरुषः शब्दानां प्रयोगे साधुः इति न ब्रूमः अस्माभिः अप्रयुक्ताः इति। किं तर्हि लोके अप्रयुक्ताः इति? इदानीं तावत् भवता एव प्रयुञ्जानः एव भवान् आह इति द्वितीयं, तद्वत् तृतीयं। तस्य उभयस्य निराकरणं ननु मया प्रयुक्तम् अतः प्रयुक्तमेव अप्रयुक्तम् इति न इति मम प्रयोगम् आधारीकृत्य अहं न वदामि। अपि तु मद्भिन्न लोकप्रयोगम् आश्रित्य एव अप्रयुक्ताः शब्दाः इति वदामि। यदप्युच्यते कश्चेदानीम् अन्यो भवज्जातीयकः पुरुषः शब्दानां प्रयोगे साधुः स्यात् इति न ब्रूमः अस्माभिः अप्रयुक्ताः परन्तु लोकैः अप्रयुक्ताः, लोके अप्रयुक्ताः। एवञ्च त्रयाणामपि निराकरणानां पुनः निराकरणं कृतम्। आक्षेप संगति साधक भाष्यं। तदनन्तरं ननु इदानीं लोके अप्रयुक्तः इति उक्तवान् किल। लोके इत्युक्ते भवानपि लोके अन्तर्भूतः एव किल। ननु च भवानप्याभ्यन्तरः लोके। लोके आभ्यन्तरः इत्युक्ते लोकान्तर्गतः एव किल भवान्। तर्हि लोके अप्रयुक्तः इत्युक्ते भवता अपि अप्रयुक्तः इति स्यात्, परन्तु तथा नास्ति। भवता प्रयुज्यते इति कृत्वा भवानपि लोके अन्तर्भूतः इति कृत्वा यदि भवता प्रयुज्यते तर्हि लोकेनापि प्रयुक्तः इत्येव किल सिद्ध्यति। किमर्थं मया प्रयुक्तं परन्तु लोके अप्रयुक्तम् इति किमर्थम् एवं भेदः प्रदर्श्यते इति पुनः पृच्छति भाष्यकारः। ननु च भवानप्यभ्यन्तरः लोके, लोके अभ्यन्तरः। तदनन्तरं वदति सत्यम् अहं लोके अभ्यन्तरः अन्तर्भूतः परन्तु अहमेव न लोकः किल। एवञ्च मद्भिन्नः लोकः अस्ति इति सः वदति। अभ्यन्तरोऽहं लोके न तु अहं लोकः भवतु। इतः परं तावत् वास्तविक अस्त्यप्रयुक्तः इति आक्षेपस्य समाधानम् उच्यते। इतः परम् अस्त्यप्रयुक्तः इति चेत् न अर्थे शब्दप्रयोगात्। तस्य
अस्त्यप्रयुक्तः इति वादस्य प्रथमं निराकरणं। ननु यदि एकः शब्दः अस्ति तस्य यदि अर्थोपि अस्ति, उचितः अर्थोपि अस्ति, तर्हि सः अप्रयुक्तः इति कथनं तावत् असाधु। किं कारणं? तस्य शब्दस्य एकः अर्थः विद्यते, वाच्यार्थः विद्यते। यदि वाच्यार्थः विद्यते तर्हि तं वाच्यार्थं प्रतिपादयितुं सः शब्दः अवश्यं प्रयुक्तः स्यात्। अस्त्यप्रयुक्तः इति चेत् न अर्थे शब्दप्रयोगात्। अस्त्यप्रयुक्तः इति चेत् तन्न किं कारणम्? अर्थे शब्दप्रयोगात्। अर्थे शब्दाः प्रयुज्यन्ते, सन्ति च येषां शब्दानाम् अर्थाः। तर्हि एतेषां शब्दानाम् अर्थाः सन्ति, तर्हि तान् अर्थान् बोधयितुम् एते शब्दाः अवश्यं प्रयोक्तव्याः एव। सन्ति च येषां शब्दानाम् अर्थाः, येषु अर्थेषु प्रयुज्यन्ते एते इति प्रथमं निराकरणम्। तदनन्तरम् अप्रयोगः प्रयोगान्यत्वात्, अथवा त्वया किमुक्तं साधुभिः न प्रयुक्ताः एते शब्दाः, परन्तु एतेषां शब्दानां व्याकरणरीत्या प्रक्रिया प्रदर्श्यते। तर्हि साधुभिः अप्रयुक्तानां शब्दानां यदि प्रक्रिया क्रियते तर्हि अपशब्दानां प्रक्रिया क्रियते इति किल फलति इति त्वया उक्तं। तथा मास्तु, तत्र तेषां शब्दानां वाच्यार्थाः सन्ति इति कृत्वा ते शब्दाः तेषु अर्थेषु अवश्यं प्रयोक्तव्याः एव। परन्तु बहुभिः ते शब्दाः न प्रयुज्यन्ते इति किमर्थम् इति पृष्टे तस्मिन्नेव अर्थे अन्ये केचन पर्यायशब्दाः प्रयुज्यन्ते। अप्रयोगः प्रयोग अन्यत्वात् इत्युक्ते ऊष तेर चक्र पेच इति एतेषां ये अर्थाः तानेव अर्थान् प्रतिपादयितुम् अन्यः प्रयोगः अस्ति, अन्ये शब्दाः सन्ति। अप्रयोगः खल्वप्येषां शब्दानां न्याय्यः। तत्र शास्त्रेण तत्र येषां शब्दानां प्रक्रिया प्रदर्शिता, ते शब्दाः अवश्यं प्रयोक्तव्याः एव इति न। तेषां स्थाने अन्येपि शब्दाः यदि सुलभाः भवेयुः तर्हि प्रयुज्यन्ते एव। प्रायः तिङन्तशब्दानां स्थाने अस्माभिः कृदन्तशब्दाः प्रयुज्यन्ते, सौलभ्यं मनसि निधाय। तद्वत् कुतः? प्रयोगान्यत्वात्। यदेतेषां शब्दानाम् अर्थे अन्यान् शब्दान् प्रयुञ्जते। कथं? तद्यथा ऊष इत्यस्य शब्दस्य अर्थे क्व यूयम् उषिताः, तत्र यूयम् ऊष तस्मिन् अर्थे क्व यूयम् उषिताः इति प्रयुज्यते। तेर क्व यूयं तीर्णाः, चक्र क्व यूयं कृतवन्तः, पेच क्व यूयं पक्ववन्तः। तर्हि कृदन्तशब्दाः एते प्रयुज्यन्ते इति कारणात् ते प्रयोगे न दृश्यन्ते इति द्वितीयं समाधानं। तृतीयम् अप्रयुक्ते दीर्घसत्रवत्। तदनन्तरं सः पृच्छति, ननु वस्तुतः एतेषाम् ऊष तेर पेच चक्र इति एतादृशानां सर्वेषां प्रयोगः नास्ति। एतेषाम् अर्थाः सन्ति, तथापि प्रयोगे न सन्ति। साधुभिः न प्रयुज्यन्ते एते शब्दाः। यदि प्रयोगे न सन्ति तर्हि किमर्थम् एतेषां शब्दानाम् अनुशासनं कर्तव्यम् इति चेत् तदानीं वदति, ननु एषः सम्प्रदायः। केचन विषयाः सन्ति, तेषां विषयाणाम् आदरणं यद्यपि लोकः करोति अथवा न करोति, तथापि शास्त्रकारैः तेषां विषयाणां प्रतिपादनं कर्तव्यमेव। अस्माकं लोकेपि व्यवहारेपि बहवः विधयः सन्ति, बहूनि शासनानि सन्ति। तानि शासनानि तानि विधीन् अथवा ताः आज्ञाः कोऽपि लोकः न अनुसरति। कोऽपि लोकः न अनुसरति इति कृत्वा तस्य शासनस्य निष्कासनं कुर्मः वा, तस्याः आज्ञायाः निष्कासनं कुर्मः वा?
तस्य विधेः निष्कासनं न तत्सर्वं न कुर्मः। लोकः अनुसरति वा न वा, परन्तु लोकेन अनुसर्तव्यम् इति मनसि निधाय केचन विषयाः अस्माभिः अनुशासने, शासने वा भवतु, आज्ञायां वा भवतु, विधिषु वा भवतु, केचन विषयाः अस्माभिः तत्र अन्तर्भाव्यन्ते एव। तद्वत् तत्र वैदिकम् उदाहरणमस्ति अप्रयुक्ते दीर्घसत्रवति इति। सत्रयागः अस्ति, कोऽपि सत्रयागं न करोति। किं कारणं? कोऽपि सत्रयागं कर्तुं न शक्नोति। किं कारणं? तावत्पर्यन्तमयं न जीवति। किं कारणं? तत्र शतवर्षाणि यावत् अथवा सहस्रवर्षाणि यावत् सः सत्रयागः अनुष्ठेयः। तावत्पर्यन्तं कोऽपि न तिष्ठति। सम्पूर्णशतं समाः किं यागार्थमेव व्ययीकर्तुं कोऽपि शक्नोति? नैव शक्नोति। यः सर्वथा जीवति सः शतं जीवति इति उक्तं किल। एवं च केनापि सत्रयागः न अनुष्ठातुं शक्यः, तथापि ऋषयः किं कुर्वन्ति? सत्रयागस्य प्रक्रियादिविषये विचारान् प्रकटीकुर्वन्ति। तद्वदेव यद्यपि एते शब्दाः ऊषा, तेर, चक्र, पेच इति एते शब्दाः अथवा एतादृशशब्दाः यद्यपि न प्रयोगे सन्ति, यद्यपि न सन्ति प्रयोगे, तथापि शास्त्रसरणिः, शास्त्रप्रक्रिया इति कृत्वा तेषामपि अनुशासनं कर्तव्यमेव। तत्र दोषः नास्ति। शास्त्रेण व्यर्थकार्यं क्रियते इति न चिन्तनीयं। किञ्च साधुभिः न प्रयुक्तः इति कृत्वा ते शब्दाः अपशब्दाः इत्यपि न चिन्तनीयम्। अप्रयुक्ते दीर्घसत्रवत् यद्यपि अप्रयुक्ताः एते शब्दाः अवश्यं दीर्घसत्रवत् लक्षणेन अनुविधेयाः। दीर्घसत्रं यथा वा लक्षणेन अनुविधीयते तद्वत् एतेपि लक्षणेन अनुविधेयाः शब्दाः। तद्यथा दीर्घसत्राणि, दीर्घसत्रयागाः, वार्षशतिकानि, वार्षशतिकानि इत्युक्ते वर्षशतं तावत् अनुष्ठेयानि। वार्षसहस्रिकाणि, वर्षसहस्रं वा सहस्रिकानि च न च अद्यत्वे कश्चिदप्याहरति। तादृशयागम् आहर्तुं कोऽपि न प्रभवति। आहर्तुं नाम अनुष्ठातुं। कदाचित् कोऽपि ऋषिः तथा कृतवान् स्यात्। यः तद् चिरजीवी ऋषिः आसीत् तेन सा तादृशयागः अनुष्ठितः स्यान्नाम। न च अद्यत्वे कश्चिदप्याहरति। केवलं ऋषिसम्प्रदायः धर्मः। सः धर्मः इत्युक्ते तत्र कश्चन अनुष्ठेयः विद्यते, अनुष्ठेयं कर्म विद्यते। एवञ्च ऋषिसम्प्रदायः, तत्र ऋषिसम्प्रदाये आगतं किञ्चित् कर्म एव धर्मः। अतः ऋषिसम्प्रदायः धर्मः इति कृत्वा यद्यपि न शक्नोति कोऽपि कर्तुं, तथापि याज्ञिकाः शास्त्रेण अनुविदधते। याज्ञिकाः किं कुर्वन्ति? तत्र तेषां यागानां, सत्रयागानां स्वरूपादिवर्णनं कुर्वन्ति एव। तद्वद् अत्रापि इति एतत् किञ्चित् समाधानं। प्रथमं तावत् अस्त्य प्रयुक्तः इति चेत् न अर्थे शब्दप्रयोगात् इति, तदनन्तरं तावत् प्रयोगान्यत्वात् इति द्वितीयः हेतुः, अप्रयुक्तोपि दीर्घसत्रवती इति तृतीयः। चतुर्थः निराकरणे चतुर्थवार्तिकं किम् इत्युक्ते सर्वे देशान्तरे इति वदति। यद्यपि एते शब्दाः अस्मिन् देशे न प्रयुज्यन्ते, तथापि अन्यस्मिन् देशे अवश्यम् एते शब्दाः ऊषा, तेर, पेच इत्येतादृशशब्दाः अवश्यं प्रयोगे भवेयुः एव। सर्वे देशान्तरे, सर्वे खल्वप्येते शब्दाः देशान्तरेषु प्रयुज्यन्ते इति भाष्यकाराः वदन्ति। सः वदति न यदि देशान्तरे प्रयुज्यन्ते तर्हि ते शब्दाः उपलब्धाः भवेयुः किल, परन्तु कुत्रापि अहं तान् शब्दान् न पश्यामि, न चैव उपलभ्यन्ते इति सः आक्षिपति। तदानीं भाष्यकारः वदति न उपलभ्यते वा तर्हि उपलब्धये यत्नः क्रियतां, यत्नं कुरु। तत्र यावत्पर्यन्तं तेषाम् उपलब्धिः भवति तावत्पर्यन्तं यत्नं कुरु। उपलब्धौ यत्नः क्रियताम्। अहं किम् उक्तवान्? सर्वे देशान्तरे इत्युक्ते अन्यः देशः देशान्तरम्, अन्यः देशः इति समीपे विद्यमानं देशं स्वीकृतवान् वा? पश्य, महान् शब्दस्य प्रयोगविषयः
शब्दस्य प्रयोगविषयः इत्युक्ते शब्दः कुत्र कुत्र प्रयोगे विषयः सन् विद्यते इति पृष्टे इत्युक्ते शब्दप्रयोगं कुत्र कुत्र कुर्वन्ति जनाः इति पृष्टे सप्तद्वीपा वसुमती अस्ति भूमिः तावत् भूमौ सप्तद्वीपानि सन्ति भूमौ तत्र सर्वत्र गतवान् वा तत्र सर्वत्र उपलभ्यर्थं यत्नं कृतवान् वा त्रयः लोकाः देशान्तरमिति उक्तवान् इदानीं त्रयः लोकाः सन्ति भूलोकः इदानीं भुवः सुवः इति त्रयः लोकाः तत्र इतरलोकेषु अन्वेषणं कृतवान् वा चत्वारः वेदाः अयं देशविषये वसुमती सप्तद्वीपा वसुमती त्रयः लोकाः इति उक्तं तदनन्तरं तावत् ग्रन्थविषये चत्वारः वेदाः ऋग्यजुस्सामाथर्वाणि इति तावत् चत्वारः वेदाः तत्र चतुरः अपि वेदान् दृष्टवान् वा स रहस्याः सर्वेषाम् अपि वेदानां रहस्यग्रन्थाः सन्ति सर्वाणि रहस्यानि पठितवान् वा बहुधा भिन्नाः कथम् एकशतम् अध्वर्युशाखाः इत्युक्ते यजुर्वेदस्य 100 भेदाः सन्ति सहस्रवर्त्मा सामवेदः सामवेदस्य 100 शाखाः सन्ति 21 बाह्वृच्यं 21 शाखाः सन्ति ऋग्वेदस्य 9 अथर्वणः वेदः 9 शाखाः सन्ति अथर्वणवेदस्य तदनन्तरं वाको वाक्यमस्ति इतिहासः अस्ति पुराणमस्ति वैद्यकमस्ति एतावत् शब्दस्य प्रयोगविषयः इत्युक्ते यत्र सर्वत्र सप्तद्वीपेषु अपि शब्दाः प्रयुज्यन्ते सर्वत्र विद्यमानान् शब्दान् दृष्ट्वा आलोचनां कृत्वा अस्ति प्रयुक्तः इति वदसि किं त्रयः लोकाः त्रिष्वपि लोकेषु अन्विष्य एते शब्दाः अप्रयुक्ताः इति वदसि किं चतुरः अपि वेदान् अन्विष्य अप्रयुक्ताः एते इति वदसि किं रहस्यग्रन्थान् सर्वान् अपि पठित्वा तत्र एते अप्रयुक्ताः इति वदसि किं किञ्च एकैकस्यापि वेदस्य एव एतादृश शाखाः सन्ति सर्वं दृष्टवान् वा वाको वाक्यम् इतिहासः पुराणं वैद्यकं सर्वं दृष्टवान् वा एतावन्तं शब्दस्य प्रयोगविषयं वस्तुतः तत्सर्वं त्वया श्रुतम् इत्यपि अहं न विश्वसिमि इति वदति भाष्यकारः एतावन्तं शब्दस्य प्रयोगविषयं शब्दप्रयोगस्य विषयाः सन्ति एते सर्वे अननुनिशम्य एतत् सर्वमपि अश्रुत्वा सन्त्यप्रयुक्ताः इति वचनं तावत् केवलं साहसमात्रं सहसा त्वया उक्तं वस्तुतः तत् सत्यं न एतस्मिंश्च अतिमहति शब्दस्य प्रयोगविषये किञ्च शब्दस्य प्रयोगविषयः महान् अस्ति तत्र ते शब्दाः तत्र नियतविषयाः दृश्यन्ते किञ्च ते केचन शब्दाः तस्मिन् अर्थे नियताः सन्ति देशे अपि नियताः सन्ति तद्यथा शवतिः गतिकर्मा कम्बोजेष्वेव भाषितः भवति शवतिः इति शब्दः गत्यर्थके कम्बोजे प्रयुज्यते स एव धातुः विकारे आर्यदेशे प्रयुज्यते विकारे येन आर्याः भाषन्ते शवः इति हम्मतिः सुराष्ट्रेषु रंहतिः प्राच्यमध्येषु गमिमेव तु आर्याः प्रयुञ्जते दातिः लवनार्थे प्राच्येषु दात्रम् उदीच्येषु एवञ्च एकैकः अपि शब्दः तस्मिन् अर्थे एव तस्मिन् देशे एव प्रयुज्यते अन्यस्मिन् देशे न प्रयुज्यते एवम् उक्त्वा तस्य निराकरणं कृत्वा अन्ते अप्रयुक्ताः इति वदसि किल तेपि शब्दाः प्रयुक्ताः एव सन्ति ये चाप्येते भवतः अप्रयुक्ताः अभिमताः शब्दाः एतेषामपि प्रयोगः दृश्यते क्व वेदे इति प्रदर्शयति तद्यथा यद्वो रेवत्यन्तम् ऊष इति प्रयोगः अस्ति यन्मे नरः श्रुत्यं ब्रह्मचक्र इति चक्रशब्दः प्रयुक्तः यत्रानश्चरसा जरदं तनूनाम् इति एते शब्दाः प्रयोगे सन्ति इति प्रदर्शितवान् अतः अस्य निराकरणं कृतम् एतावता शब्दविषयप्रदर्शन अधिकरणम् इत्युक्ते शब्दस्य एतावन्तः विषयाः सन्ति इति एतावता इदम् अधिकरणं समाप्तिमेति श्रीगुरुभ्यो नमः।